ॐ नमो नारायणाय। अष्टाक्षरमाहात्म्यम्। श्रीशुक उवाच। किं जपन्मुच्यते तात सततं विष्णुतत्परः संसारदुःखात् सर्वेषां हिताय वद मे पितः। व्यास उवाच। अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमम्। यं जपन्मुच्यते मर्त्यो जन्म संसारबन्धनात्। ऋतपुण्डरीकमध्यस्थम् शङ्खचक्रगदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्यात् जपं द्विजः। एकान्ते निर्जनस्थाने विष्णवग्रे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै। अष्टाक्षरस्य मन्त्रस्य ऋषिर्नारायणः स्वयं। छन्दस्य देवी गायत्री परमात्मा च देवता। शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते। मोङ्कारं वर्णतः कृष्णं नाकारं रक्तमुच्यते। ह्राङ्कारं कुङ्कुमाभं तु यकारं पीतमुच्यते। णाकारमञ्जनाभं तु यकारं बहुवर्णकम्। ॐ नमो नारायणायेति मन्त्रः सर्वार्थसाधकः। भक्तानां जपतां तात स्वर्गमोक्षफलप्रदः। वेदानां प्रणवेनैष सिद्धो मन्त्रः सनातनः। सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः। एनमष्टाक्षरं मन्त्रं जपन्नारायणं स्मरेत् सन्ध्यावसाने सततं सर्वपापैः प्रमुच्यते। एष एव परो मन्त्रः एष एव परं तपः। एष एव परो मोक्षः एष स्वर्ग उदाहृतः। सर्ववेदरहस्येभ्यः सार एष समुद्धृतः। विष्णुना वैष्णवानां हि हिताय मनुजां पुरा। एवं ज्ञात्वा ततो विप्रो षष्ठाक्षरमिमं स्मरेत्। स्नात्वा शुचिः शुचो देशे जपेत् पापविशुद्धये। जपे दाने च होमे च गमने ध्यानपवर्वसु। जपेन्नारायणं मन्त्रं कर्म पूर्वे परे तथा। जपेत् सहस्रं नियुतं शुचिर्भूत्वा समाहितः। मासि मासे तु द्वादश्यां विष्णुभक्तो द्विजोत्तमः। स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं सतम्। स गच्छेत् परमं देवं नारायणमनामयम्। गन्धपुष्पादिभिर्विष्णु मनेनाराध्य यो जपेत्। महापातकयुक्तोऽपि मुच्यते नात्र संशयः। हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत्। सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिम्। प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति। द्वितीयेन तु लक्ष्येण मनुसिद्धिमवाप्नुयात्। तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात्। चतुर्थेन तु लक्ष्येण हरेः सामीप्यमाप्नुयात्। पञ्चमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात्। तथा षष्ठेन लक्ष्येण भवेद्विष्णुः स्थिरा मतिः। सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते। अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति। स्वस्वधर्मसमायुक्तो जपं कुर्यात् द्विजोत्तमः। एतत् सिद्धिकरं मन्त्रमष्टाक्षरमतीन्द्रितः। दुः स्वप्नासुरपैशाचा उर्गा ब्रह्मराक्षसा
जापिनं नोपसर्पन्ति चौरशूद्राधयस्तथा एकाग्रमनसा व्यग्रो विष्णुभक्तो दृढवतः जपेन्नारायणं मन्त्रमेतन्मृत्युभयापहम् मन्त्राणां परमो मन्त्रो देवतानां च दैवतम् गुह्यानां परमं गुह्या मोङ्काराद्यक्षराष्टकम् आयुष्यं धनपुत्राश्च पशून् विद्यां महध्यशः धर्मार्थकाममोक्षाश्च लभते च जपन्नरः एतत् सत्यं च धर्म्यं च वेदश्रुतिनिदर्शनात् एतत् सिद्धिकरं निर्णां मन्त्ररूपं न संशयः ऋषयः पितरो देवा सिद्धास्तव सुरराक्षसः एतदेव परं जपत्वा परां सिद्धिमितो गतः ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तर्विधानतः अन्तकाले जपेनेति तद्विष्णुः परमं पदम् नारायणाय नमः इत्ययमेव सत्यम् संसारघोरविषसंहरणाय मन्त्रः शृण्वन्तु भव्यमतयो मुदितास्वरागा उच्चैस्तरामुपदिशाम्यहमूर्ध्वबाहु भूर्ध्वबाहुरध्याहम् सत्यपूर्वं ब्रवीम्यहम् हे पुत्र शिष्या शृणुता न मन्त्रो अष्टाक्षरात् परः सत्यं सत्यं पुनः सत्यमुत्क्षिप्य भुजमुच्यते वेदाशास्त्रं परं नास्ति न देवः केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इति एतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदम् कथाश्च विविधा प्रोक्ता मया भज जनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखविनाशनम् जपपुत्र महाबुद्धे यदि सिद्धिमपीप्ससि इदं स्तवं व्यासमुखात्तु निःसृतम् सन्ध्यात्रये ये पुरुषा पठन्ति ते द्योतपाण्डुर्पटा इव राजहंसा संसारसागरमपेतभयास्तरन्ति किं जपन्मुच्यते तात सततं विष्णु तत्परः संसारदुःखात् सर्वेषां हिताय वद मे पितः व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमम् यं जपन्मुच्यते मर्त्यो जन्म संसारबन्धनात् ऋतपुण्डरीकमध्यस्थं शङ्खचक्रगदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्यात् जपं द्विजः एकान्ते निर्जनस्थाने विष्णवग्रे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मन्त्रस्य ऋषिर्नारायणः स्वयं छन्दस्य देवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोङ्कारं वर्णतः कृष्णं नाकारं रक्तमुच्यते राङ्कारं कुङ्कुमाभं तु यकारं पीतमुच्यते णाकारमञ्जनाभं तु यकारं बहुवर्णकम् ॐ नमो नारायणायेति मन्त्रः सर्वार्थसाधकः भक्तानां जपतां तात स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनैष सिद्धो मन्त्रः सनातनः
सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मन्त्रम् जपन्नारायणं स्मरेत् सन्ध्यावसाने सततम् सर्वपापैः प्रमुच्यते एष एव परो मन्त्रः एष एव परं तपः एष एव परो मोक्षः एष स्वर्ग उदाहृतः सर्ववेदरहस्येभ्यः सार एष समुद्धृतः विष्णुना वैष्णवानां हि हिताय मनुजां पुरा एवं ज्ञात्वा ततो विप्रो हृष्टाक्षरमिमं स्मरेत् स्नात्वा शुचिः शुचो देशे जपेत् पापविशुद्धये जपे दाने च होमे च गमने ध्यानपवर्वसु जपे नारायणं मन्त्रं कर्म पूर्वे परे तथा जपेत् सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासि मासे तु द्वादश्यां विष्णुभक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं सतम् स गच्छेत् परमं देवं नारायणमनामयम् गन्धपुष्पादिभिर्विष्णु मनेनाराध्य यो जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिम् प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मनुसिद्धिमवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरेः सामीप्यमाप्नुयात् पञ्चमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद् विष्णुः स्थिरामतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति स्वस्वधर्म समायुक्तो जपं कुर्यात् द्विजोत्तमः एतत् सिद्धिकरं मन्त्रमष्टाक्षरमतीन्द्रितः तुः स्वप्नासुरपैशाच उर्गा ब्रह्मराक्षसा जापिनं नोपसर्पन्ति चौरशूद्राधयस्तथा एकाग्रमनसा व्यग्रो विष्णुभक्तो दृढवतः जपेन्नारायणं मन्त्रमेतन्मृत्युभयापहम् मन्त्राणां परमो मन्त्रो देवतानां च दैवतम् गुह्यानां परमं गुह्या मोङ्काराद्यक्षराष्टकम् आयुष्यं धनपुत्राश्च पशून् विद्यां महध्यशः धर्मार्थकाममोक्षाश्च लभते च जपन्नरः एतत् सत्यं च धर्म्यं च वेदश्रुतिनिदर्शनात् एतत् सिद्धिकरं निर्णाम मन्त्ररूपं न संशयः ऋषयः पितरो देवा सिद्धास्तौ सुरराक्षसः एतदेव परं जपत्वा परं सिद्धिमितो गतः ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तर्विधानतः अन्तकाले जपेनेति तद्विष्णुः परमं पदम् नारायणाय नमः इत्ययमेव सत्यम् संसारघोरविषसंहरणाय मन्त्रः शृण्वन्तु भव्यमतयो मुदितास्वरागा उच्चैस्तरामुपदिशाम्यहमूर्ध्वबाहु भूर्ध्वबाहुरध्याहम् सत्यपूर्वं ब्रवीम्यहम् हे पुत्र शिष्या शृणुत न मन्त्रो अष्टाक्षरात् परः
सत्यं सत्यं पुनः सत्यमुत्क्षिप्य भुजमुच्यते वेदाशास्त्रं परं नास्ति न देवः केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इति एतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदम् कथाश्च विविधा प्रोक्ता मया भज जनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखविनाशनम् जपपुत्र महाबुद्धे यदि सिद्धिमपीप्ससि इदं स्तवं व्यासमुखात् तु निःसृतम् सन्ध्यात्रये ये पुरुषा पठन्ति ते द्योतपाण्डुर्पटा इव राजहंसा संसारसागरमपेतभयास्तरन्ति किं जपन्मुच्यते तात सततं विष्णु तत्परः संसारदुःखात् सर्वेषां हिताय वद मे पितः व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमम् यं जपन्मुच्यते मर्त्यो जन्म संसारबन्धनात् ऋतपुण्डरीकमध्यस्थं शङ्खचक्रगदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्यात् जपं द्विजः एकान्ते निर्जनस्थाने विष्णवग्रे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मन्त्रस्य ऋषिर्नारायणः स्वयं छन्दस्य देवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोङ्कारं वर्णतः कृष्णं नाकारं रक्तमुच्यते राङ्कारं कुङ्कुमाभं तु यकारं पीतमुच्यते णाकारमञ्जनाभं तु यकारं बहुवर्णकम् ॐ नमो नारायणायेति मन्त्रः सर्वार्थसाधकः भक्तानां जपतां तात स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनेश सिद्धो मन्त्रः सनातनः सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मन्त्रं जपन्नारायणं स्मरेत् सन्ध्यावसाने सततं सर्वपापैः प्रमुच्यते एष एव परो मन्त्रः एष एव परं तपः एष एव परो मोक्षः एष स्वर्ग उदाहृतः सर्ववेदरहस्येभ्यः सार एष समुद्धृतः विष्णुना वैष्णवानां हि हिताय मनुजां पुरा एवं ज्ञात्वा ततो विप्रो षष्ठाक्षरमिमं स्मरेत् स्नात्वा शुचिः शुचो देशे जपेत् पापविशुद्धये जपेदाने च होमे च गमने ध्यानपवर्वसु जपेन्नारायणं मन्त्रं कर्म पूर्वे परे तथा जपेत् सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासि मासे तु द्वादश्यां विष्णुभक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं सतं स गच्छेत् परमं देवं नारायणमनामयम् गन्धपुष्पादिभिर्विष्णु मनेनाराध्य यो जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिम्
प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मनुसिद्धिमवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरेः सामीप्यमाप्नुयात् पंचमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद्विष्णुः स्थिरामतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति स्वस्वधर्म समायुक्तो जपं कुर्याद्विजोत्तमः एतत् सिद्धिकरं मन्त्रमष्टाक्षरमतीन्द्रितः तुः स्वप्नासुरपैशाच उर्गा ब्रह्मराक्षसा जापिनं नोपसर्पन्ति चौरशूद्राधयस्तथा एकाग्रमनसा व्यग्रो विष्णुभक्तो दृढवतः जपेन्नारायणं मन्त्रमेतन्मृत्युभयापहम् मन्त्राणां परमो मन्त्रो देवतानां च दैवतम् गुह्यानां परमं गुह्या मोङ्काराद्यक्षराष्टकम् आयुष्यं धनपुत्राश्च पशून् विद्यां महध्यशः धर्मार्थकाममोक्षाश्च लभते च जपन्नरः एतत् सत्यं च धर्म्यं च वेदश्रुतिनिदर्शनात् एतत् सिद्धिकरं निर्णाम मन्त्ररूपं न संशयः ऋषयः पितरो देवा सिद्धास्तवसुरराक्षसः एतदेव परं जपत्वा परं सिद्धिमितो गतः ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तरविधानतः अन्तकाले जपेनेति तद्विष्णुः परमं पदम् नारायणाय नमः इत्ययमेव सत्यम् संसारघोरविषसंहरणाय मन्त्रः शृण्वन्तु भव्यमतयो मुदितास्त्वरागा उच्चैस्तरामुपदिशाम्यहमूर्ध्वबाहु भूर्ध्वबाहुरध्याहम् सत्यपूर्वं ब्रवीम्यहम् हे पुत्र शिष्या शृणुता न मन्त्रो अष्टाक्षरात् परः सत्यं सत्यं पुनः सत्यमुत्क्षिप्य भुजमुच्यते वेदाशास्त्रं परं नास्ति न देवः केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इति एतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदम् कथाश्च विविधा प्रोक्ता मया भज जनार्दनम् अष्टाक्षरमिमं मन्त्रम् सर्वदुःखविनाशनम् जपपुत्र महाबुद्धे यदि सिद्धिमपीप्ससि इदं स्तवं व्यासमुखात् निःसृतम् सन्ध्यात्रये ये पुरुषा पठन्ति ते द्योतपाण्डुर्पटा इव राजहंसा संसारसागरमपेतभयास्तरन्ति किं जपन्मुच्यते तात सततं विष्णु तत्परः संसारदुःखात् सर्वेषां हिताय वद मे पितः व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमम् यं जपन्मुच्यते मर्त्यो जन्म संसारबन्धनात् ऋतपुण्डरीकमध्यस्थं शङ्खचक्रगदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्यात् जपं द्विजः एकान्ते निर्जनस्थाने
विष्णवग्रे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मन्त्रस्य ऋषिर्नारायणः स्वयं छन्दस्य देवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोङ्कारं वर्णतः कृष्णं नाकारं रक्तमुच्यते राङ्कारं कुङ्कुमाभं तु यकारं पीतमुच्यते णाकारमञ्जनाभं तु यकारं बहुवर्णकम् ॐ नमो नारायणायेति मन्त्रः सर्वार्थसाधकः भक्तानां जपतां तात स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनेश सिद्धो मन्त्रः सनातनः सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मन्त्रं जपन्नारायणं स्मरेत् सन्ध्यावसाने सततं सर्वपापैः प्रमुच्यते एष एव परो मन्त्रः एष एव परं तपः एष एव परो मोक्षः एष स्वर्ग उदाहृतः सर्ववेदरहस्येभ्यः सार एष समुद्धृतः विष्णुना वैष्णवानां हि हिताय मनुजां पुरा एवं ज्ञात्वा ततो विप्रो षष्ठाक्षरमिमं स्मरेत् स्नात्वा शुचिः शुचो देशे जपेत् पापविशुद्धये जपे दाने च होमे च गमने ध्यानपवर्वसु जपे नारायणं मन्त्रं कर्म पूर्वे परे तथा जपेत् सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासि मासे तु द्वादश्यां विष्णुभक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं सतम् स गच्छेत् परमं देवं नारायणमनामयम् गन्धपुष्पादिभिर्विष्णु मनेनाराध्ययो जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिम् प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मनुसिद्धिमवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरेः सामीप्यमाप्नुयात् पञ्चमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद् विष्णुः स्थिरा मतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति स्वस्वधर्म समायुक्तो जपं कुर्यात् द्विजोत्तमः एतत् सिद्धिकरं मन्त्रमष्टाक्षरमतीन्द्रितः तुः स्वप्नासुरपैशाच उर्गा ब्रह्मराक्षसा जापिनं नोपसर्पन्ति चौरशूद्राधयस्तथा एकाग्रमनसा व्यग्रो विष्णुभक्तो दृढवतः जपेन्नारायणं मन्त्रमेतन्मृत्युभयापहम् मन्त्राणां परमो मन्त्रो देवतानां च दैवतम् गुह्यानां परमं गुह्या मोङ्काराद्यक्षराष्टकम् आयुष्यं धनपुत्राश्च पशून् विद्यां महध्यशः धर्मार्थकाममोक्षाश्च लभते च जपन्नरः एतत् सत्यं च धर्म्यं च वेदश्रुतिनिदर्शनात् एतत् सिद्धिकरं निर्णाम
मन्त्ररूपं न संशयः ऋषयः पितरो देवा सिद्धास्तौ सुरराक्षसः एतदेव परं जपत्वा परं सिद्धिमितो गतः ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तरविधानतः अन्तकाले जपेनेति तद्विष्णुः परमं पदम् नारायणाय नमः इत्ययमेव सत्यम् संसारघोरविषसंहरणाय मन्त्रः शृण्वन्तु भव्यमतयो मुदितास्वरागा उच्चैस्तरामुपदिशाम्यहमूर्ध्वबाहु भूर्ध्वबाहुरध्याहम् सत्यपूर्वं ब्रवीम्यहम् हे पुत्र शिष्या शृणुता न मन्त्रो अष्टाक्षरात् परः सत्यं सत्यं पुनः सत्यमुत्क्षिप्य भुजमुच्यते वेदाशास्त्रं परं नास्ति न देवः केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इति एतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदम् कथाश्च विविधा प्रोक्ता मया भज जनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखविनाशनम् जपपुत्र महाबुद्धे यदि सिद्धिमपीप्ससि इदं स्तवं व्यासमुखात्तु निःसृतम् सन्ध्यात्रये ये पुरुषा पठन्ति ते द्योतपाण्डुर्पटा इव राजहंसा संसारसागरमपेतभयास्तरन्ति श्रीनरसिंहपुराणे अष्टाक्षरमाहात्म्यं नाम श्रीनारायणार्पणमस्तु। ॐ श्री विष्णवे नमः।